हरि ओम सर्वेभ्यः नमांसि। प्रिय छात्राः, एतावत्पर्यन्तम् अस्माभिः केन्द्रीयप्रवृत्तमापनानि अधीतानि। अद्य वयं प्रामाणिकविचलनम् इति संख्याशास्त्रे वर्तते। वस्तुतः शैक्षिक अनुसन्धाने प्रामाणिकविचलनस्य महती आवश्यकता वर्तते। यद्यपि केन्द्रीयप्रवृत्तिमापनस्य मध्यमानमपि प्रमुखं भजते, तथापि मध्यमान अनन्तरं प्रामाणिकविचलनस्य अपि आवश्यकता वर्तते। प्रामाणिकविचलनं यदि न जानीमः तर्हि अग्रे अधिकतया गणना कर्तुं न शक्नुमः। अद्य सर्वे अधुना वयं प्रामाणिकविचलनविषये पठामः। साम्प्रतम् अत्र प्रामाणिकविचलनं नाम किं, तत्र तस्य गणना, प्रामाणिकविचलनस्य गणना कथं क्रियते, तथापि तत्र विशेषतया यानि सूत्राणि सन्ति तानि सूत्राणि अत्र मया प्रदर्श्यते। किन्तु किञ्चित् अधिकवेगेन एव पाठयामि, यतोहि बहवः अंशाः अत्र सन्ति, अतः क्षम्यताम्। प्रामाणिकविचलनं नाम किं? वस्तुतः इतः पूर्वं केन्द्रीयप्रवृत्तमापनानि यानि अस्माभिः पठितानि, तत्र किं भवति, एकस्य प्रदत्तस्य स्थितिं सामान्यतः केन्द्रीयप्रवृत्तिमापनानि अवगमयन्ति। तैः मापनैः किं भवति, तौलनिकम् अध्ययनम् अपि सम्भवति। परन्तु यदा तुलना अस्माभिः क्रियते तदा द्वयोः प्रदत्तयोः समानं मध्यमानं दृष्ट्वा द्वौ प्रदत्तौ नितरां समानम् इति वक्तुं न शक्यते। उदाहरणतया अद्य अत्र पश्यामः। पश्यतु, अत्र संख्या प्रथमसंख्या, द्वितीयसंख्या, तृतीयसंख्या सन्ति। त्रयाणां मध्यमानं प्रायशः समानं भवति, परन्तु संख्या भिन्ना वर्तन्ते। अत्र पश्यतु, 4, 3, 7, 8, 3। अत्र पञ्च संख्याः सन्ति, अत्रापि पञ्चसंख्याः सन्ति, अत्रापि पञ्चसंख्याः सन्ति। किन्तु मध्यमानं यदा निष्कास्यते तर्हि तत्र समेषां मध्यमानं समानं भवति। अधुना सामान्यतया अत्र निष्कासयितुं शक्यते, परन्तु अङ्काः समानाः न सन्ति, किन्तु मध्यमानस्य यत् मूल्यम् आयाति तद् मूल्यं समानं भवति। मध्यमानं तु भवन्तः जानन्ति, तत् सामान्य सरलसूत्रं यत् अस्ति, दत्तांशानां निष्कासनं यदा क्रियते तेनैव सूत्रेण यदि क्रियते, पश्यन्तु अत्र सामान्यतया मध्यमानं समानम् आगच्छति। किन्तु संख्या पश्यतु, अत्र 4, 3, 7, 8, अत्र 8, 9, 1, 2, 5, अत्र 5, 5, 5। अतः एतादृशभेदः अस्माभिः मध्यमानेन निष्कासयितुं न शक्यते। तदर्थं प्रामाणिकविचलनस्य आवश्यकता वर्तते। सामान्यतया एतादृशभेदः यः मूल्येषु दृश्यते, पारस्परिकः सह एव मूल्यानां विचलनता इति अभिधीयते। अर्थात् कस्यचित् समूहस्य भिन्नानां प्राप्ताङ्कानां केन्द्रीयमानात् अन्तरं विस्तरं वा तस्य समूहस्य विचलनम् इति उच्यते। सामान्यतया विचलनं किम् इत्युक्ते, तस्य ज्ञानम् अस्माकं स्यात्। विचलनं यदि जानीमः तर्हि प्रामाणिकविचलनम् इति वक्तुं सम्यक्तया ज्ञातुं शक्नुमः। यतोहि साङ्ख्यिक्यां विचलनस्य मापनम् इति अस्ति। विचलनम् इत्युक्ते कस्यचित् समूहस्य भिन्नानां प्राप्ताङ्कानां केन्द्रीयमानात् अन्तरं वक्तुं शक्यते, अथवा तस्य रेंज
विस्तारम् इति वक्तुं शक्यते। तस्य समूहस्य यत् विचलनम् आगच्छति, समूहस्य अन्तरम् अथवा विस्तारं यत् भवति तद् भवति विचलनम्। आङ्ग्लभाषायां वेरिएबिलिटी डिवाइडेशन अथवा डिस्परेशन इति कथ्यते। मेजर्स ऑफ वेरिएबिलिटी, मेजर्स ऑफ डिवाइडेशन, मेजर्स ऑफ डिस्परेशन वा कथ्यते। विचलनस्य ज्ञानाय सांख्यिक्यां चत्वारि मापनानि सन्ति। प्रसारः, चतुर्थांश विचलनं, मध्यमान विचलनं, प्रामाणिक विचलनम् इति अस्ति। किन्तु अस्माकं पाठ्यक्रमे प्रामाणिक विचलनम् अस्ति, अतः वयं प्रामाणिक विचलनम् इति पठामः। तो प्रामाणिक विचलनं तत्र एतेन चिह्नेन ज्ञायते। यत्र कुत्रापि एच डी इति भवति अथवा सिग्मा, अस्य तत्र उच्चारणं सिग्मा इति भवति अथवा एच डी इति लिख्यते, एस डी इति लिख्यते। एच डी अथवा सिग्मा इति तस्य भवति। अग्रे गच्छामः। अधुना अत्रापि अवर्गित प्रदत्तस्य प्रामाणिक विचलनम् अथवा वर्गित प्रदत्तस्य प्रामाणिक विचलनम् अस्माभिः तत्र वयं जानीमः। अवर्गित अनग्रुप्ड डाटा यत्र भवति तत्र द्वौ विधि वर्तेते। तत्र सरलविधिः अपि अस्ति, जटिलविधिः अपि अस्ति। अधुना प्रथमतया जटिलविधिना प्रामाणिकविचलनस्य ज्ञानं कथं क्रियते तस्मिन् विषये जानीमः। अत्र एच डी अथवा सिग्मा इक्वल टू स्क्वायर रूट सिग्मा एक्स स्क्वायर डिवाइडेड बाय एन माइनस m2 इति भवति। उदाहरणरूपेण पश्यामः। अधुना 6, 8, 10 इति अस्ति। 6, 8, 10, 12, 14, 16, 18, 20, 30 भवन्ति, संख्याः भवन्ति। अत्र n कति संख्या सन्ति इत्युक्ते 9 संख्याः सन्ति। अत्र प्रथमं किं करणीयम् इत्युक्ते प्रथमं दत्तांशस्य मध्यमानं ज्ञातव्यं। तत् n/2 संख्या डिवाइडेड बाय n इक्वल टू 13 भवति। अधुना कति संख्या सिग्मा एक्स चिन्तयतु, सिग्मा एक्स स्क्वायर भवति। मध्यमानं प्रथमतया ज्ञानं करणीयम् इत्युक्ते अत्र एतेषां योगः करणीयं। योगः क्रियते तदनन्तरं डिवाइडेड n मध्ये क्रियते। योगः इत्युक्ते 117 भवति, डिवाइडेड बाय 9 13 भवति। अतः मध्यमानम् अस्माभिः ज्ञातं 13 इति। पुनः अग्रे गच्छामः। द्वितीयसोपाने किं भवति इत्युक्ते द्वितीयसोपाने दत्तांशस्य प्रतिमूल्यं वर्गः द्रष्टव्यः। वर्गः इत्युक्ते तत्र 6 × 6, 8 × 8 एवं रूपेण सर्वासां संख्यानां तत्र वर्गः निष्कासनीयः। वर्गः तृतीयसोपाने किं भवति, वर्गस्य योगः करणीयः। वर्गस्य योग अनन्तरं पुनः चतुर्थसोपाने सूत्रस्य प्रयोगः कर्तव्यः। रूट ओवर सिग्मा एक्स स्क्वायर डिवाइडेड बाय n माइनस m2। पश्यतु, सिग्मा एक्स स्क्वायर इत्युक्ते एतदेव। पूर्वं केवलं मध्यमानम् अस्माभिः निष्कासितं, परन्तु एक्स स्क्वायर एतत् 6 इत्युक्ते एक्स स्क्वायर इत्युक्ते 6 × 6 36।
अतः सिग्मा एक्स स्क्वेर् इत्युक्ते सर्वेषां दत्तांशानां योगः भवति 1686 डिवाइडेड बाय n इत्युक्ते 9 इति अस्माभिः ज्ञातम् m स्क्वेर् इत्युक्ते मध्यमानम् अस्माभिः निष्कासितं तत् 13 आगतं 13 आगतम् अस्ति अतः तस्य स्क्वेर् निष्कासनीयम् 1686 डिवाइडेड बाय 9 माइनस 13 स्क्वेर् इति 169 भवति अतः 187.33 माइनस 187.33 कुत्र आगतम् इत्युक्ते 1686 डिवाइडेड बाय 9 अस्य मूल्यं भवति 187.33 माइनस 169 यदा अस्य वियोगः क्रियते तर्हि एषा संख्या आयाति तस्य अपि स्क्वेर् रूट् निष्कासनीयं तस्य स्क्वेर् रूट् आगच्छति 4.2817 अथवा एच डी अथवा सिग्मा 4.28 इति लिखितुं शक्यते अत्र अहं 4.2817 यत् आगतम् इति लिखितं परन्तु 4.28 इति लिख्यते चेदपि साधु उत्तरं भवितुम् अर्हति अतः एषा प्रक्रिया भवति अवर्गीकृत दत्तांशस्य प्रामाणिकविचलनस्य विचलनस्य सूत्रं भवति अतः अनेन सूत्रेण एव अवर्गित दत्तांशस्य प्रामाणिकविचलनं निष्कासयितुं शक्यते पुनः अग्रे पश्यामः सरलविधिना तत्र अवर्गित दत्तांशस्य तत्तु जटिलसूत्रमासीत् अधुना सरलविधिना कथं निष्कासयितुं शक्यते बहु सरलम् अस्ति तद् एच डी अथवा सिग्मा इक्वल टू स्क्वेर रूट ओवर सिग्मा डी स्क्वेर डिवाइडेड बाय एन उदाहरणं पश्यतु अत्र सापि संख्या अस्ति 9 एन इत्युक्ते 9 इत्युक्ते 9 संख्या सन्ति तत्र अत्र प्रथमं किं करणीयं तदेव सोपानं तत्र आश्रणीयं मध्यमानं कथं निष्कासनीयम् इत्युक्ते x डिवाइडेड बाय n 13 मध्यमानम् एतावत् पर्यन्तं तु भवन्तः जानन्ति अग्रे पुनः गच्छामः तदनन्तरं किं भवति अत्र एव विशिष्टम् अस्ति तदनन्तरं d ज्ञानं करणीयं तदनन्तरं d स्क्वेर् निष्कासनीयं यद्यपि मध्यमान गणना संदर्भे अस्माभिः d कथं निष्कासनीयं d स्क्वेर् इति पठितं तत्र अत्रापि पश्यतु स्कोर x दत्तं वर्तते d कथं निष्कासितम् अत्र विशिष्टम् अस्ति अत्र सामान्यतया x माइनस x m माइनस x माइनस d निष्कासनस्य सूत्रं भवति x माइनस m इत्युक्ते तत्र मध्यमानम् अत्र पश्यतु d निष्कासनस्य सूत्रम् अस्ति d इक्वल टू x माइनस m अत्र पश्यतु x इति 6 अस्ति माइनस m मध्यमानं किम् अस्ति 13 तर्हि माइनस 7 एवं रूपेण एव किं करणीयं तत्र सर्वं निष्कासनीयम् अत्र पश्यतु 13 माइनस 8 माइनस 13 5 10 माइनस 13 12 माइनस 13 14 माइनस 13 16 माइनस 13 18 माइनस 13 20 एवं रूपेण d निष्कासनीयम् अनन्तरं d स्क्वेर् इत्युक्ते अस्य एव स्क्वेर् करणीयं 7 into 7 5 into 5 3 into 3 एवं रूपेण
डी स्क्वेर् निष्कासनम् एतत् बहु सरलम् अस्ति अत्र तु कठिनं किमपि नास्ति केवलं डी निष्कासनम् इति ज्ञानं भवति तर्हि भवति डी निष्कासनस्य सूत्रं तु सरलम् अस्ति एक्स् माइनस् एम् मध्यमानं डी निष्कासनात् पूर्वं मध्यमानं किम् इति अवश्यम् अस्माकं ज्ञानं स्यात् अधुना डी जातम् अतः सिग्मा डी स्क्वेर् इत्युक्ते अत्र संख्या सन्ति अत्र संख्यानां योगः क्रियते तर्हि सिग्मा डी स्क्वेर् आगच्छति एन् तु 9 इति ज्ञातम् अतः 168 डिवाइडेड बाय 9 18.66 तस्य स्क्वेर् रूट् इत्युक्ते अत्र बिन्दुः आगतमस्ति परन्तु 4.324 अत्र बिन्दु न स्थापनीयम् अतः सरलम् इति प्रतिभाति पुनः अग्रे पश्यामः वर्गित आवृत्तिवितरणस्य प्रामाणिक विचलनस्य अपि द्वौ विधि वर्तते अत्रापि सरलविधि अस्ति जटिलविधि अस्ति अतः अधुना प्रथमं तावत् जटिलविधिना कथं प्रामाणिकविचलनस्य ज्ञानं कर्तुं शक्यते तस्मिन् विषये पठामः तस्य सूत्रमस्ति एच डी अथवा सिग्मा इक्वल टू स्क्वेर रूट सिग्मा एफ एक्स स्क्वेर माइनस m2 डिवाइडेड बाय n अथवा सिग्मा एफ एक्स स्क्वेर डिवाइडेड बाय n माइनस m स्क्वेर इति तत् सूत्रम् अस्ति एतावत् तु प्रश्नपत्रे अथवा सामान्यतया पुस्तके भवति एतावत् तु सामान्यतया पुस्तके भवति क्लास इंटरवल अनन्तरं आवृत्ति अनन्तरं n इति अस्माकं ज्ञानं तु भवितुम् अर्हति एतत् तु प्रश्नपत्रे वा पुस्तके तु अस्ति एव अस्ति अज्युमिन् एफ एक्स स्क्वेर् इति निष्कासनीयम् अत्र यद्यपि एषा विधि दृष्ट्वा दीर्घविधि इति ज्ञायते परन्तु सरलम् अस्ति गणना एव गणनां कर्तुं कष्टं भवति किन्तु यदि एकवारं गणना सम्यक्तया क्रियते तर्हि सरलम् इति प्रतिभाति पश्यतु अत्र n40 इति ज्ञातं सूत्रमस्ति सूत्रे ये यानि पदानि सन्ति तदाधारेण मूल्यं निष्कासनीयम् अधुना n इत्युक्ते अस्माकं पार्श्वे मूल्यम् अस्ति 40 इति ज्ञातम् f इति अस्ति परन्तु f x किम् इति न जानीमः अतः f x इत्युक्ते f x निष्कासनात् पूर्वम् अत्र अजिम् मीन् एम् निष्कासनीयम् एम् तु सर्वे जानन्ति तत्र वर्गस्य मध्ये या संख्या आयाति तत् अजिम् मीन् भवति अथवा कल्पितं मध्यमानं भवति अतः 10 to 40 मध्ये 12 संख्या भवति अजिम् मीन् एवं रूपेण तत्र सर्वेषाम् अजिम् मीन् निष्कासनं 15 16 17 18 19 अत्र 17 इति भवति एवं रूपेण प्रत्येकस्य वर्गस्य अजिम् मीन् अथवा कल्पितमध्यमानं निष्कासनीयं पुनः एफ एक्स इति निष्कासनीयम् एफ एक्स किमपि नास्ति एफ इंटू एम भवति एफ एक्स एफ इंटू एम एफ एक्स भवति अनन्तरम् अस्य एव स्क्वेर् यदा क्रियते अस्माभिः तर्हि आगच्छति सिग्मा एफ एक्स निष्कासनीयं पुनः सिग्मा एफ स्क्वेर् इति निष्कासनीयम् अधुना सिग्मा एफ स्क्वेर् 55,440 जातं मूल्यम् आगतं पश्यतु अधुना अस्माकं पार्श्वे तत् सर्वम् एतदस्ति पश्यतु सिग्मा एफ एक्स स्क्वेर् आगतं खलु सिग्मा एफ स्क्वेर् आगतं
तर्हि 55 440 आगतम् एन् तु ज्ञातं 40 अत्र क्षम्यताम् अत्र 2 इति नास्ति स्क्वेर् इति लेखनीयम् आसीत् अत्र स्क्वेर् लेखनीयम् सिग्मा एफ एक्स स्क्वेर डिवाइडेड बाय एन सिग्मा एफ स्क्वेर इति 55440 आगतम् अस्ति 40 आगतम् अस्ति अनन्तरं एतत् क्रियते चेत् एम निष्कासनं सॉरी एम कथं निष्कासनीयम् इत्युक्ते प्रथमं क्षम्यताम् एम निष्कासनीयं सिग्मा एफ एक्स निष्कासनीयं सिग्मा एफ एक्स डिवाइडेड बाय एन इज इक्वल टू सिग्मा एफ एक्स 1400 अस्ति डिवाइडेड बाय 40 इज इक्वल टू 35 आगतम् एम अस्माकं कृते आगतम् एम इति 35 आगतम् एम 35 आगतम् अनन्तरम् अनेनैव सूत्रेण समीकरणं भवति तत्र 55,440 डिवाइडेड बाय 40 माइनस एम अस्माकं पार्श्वे 35 तस्य स्क्वेर् भवति चेत् 1225 आगच्छति अस्य विभाजनं क्रियते चेत् 1385 आगच्छति एवं रीत्या 161 आगच्छति अस्यैव स्क्वेर् रूट् निष्कासयामः चेत् 12.68857 यत् आगच्छति किन्तु यदा एकेन वाक्येन लिखामः वा तत्र सरलरूपं लिखामः तर्हि 12.68 इति एस्टि इति वक्तुं शक्यते अत्र केवलं किं भवति इत्युक्ते 12.68 यत् एस्टि आगतम् अत्र केवलं एफ एक्स इत्यस्य गणना एव दीर्घा वर्तते किन्तु सूत्रेण समीकरणं तु सरलम् अस्ति अहं चिन्तयामि भवन्तः सम्यक्तया भवतां ज्ञानम् अनेनैव भवति पुनः अग्रे गच्छामः सरलविधिना प्रामाणिकविचलनस्य सूत्रम् अस्ति सिग्मा अथवा एच डी इज इक्वल टू सी आई इंटू अत्र किञ्चित् वस्तुतः सी आई इंटू अत्र सामान्यतया इंटू सी आई इंटू सिग्मा स्क्वायर रूट सिग्मा एफ डी स्क्वायर डिवाइडेड बाय एन माइनस सिग्मा एफ डी डिवाइडेड बाय एन होल स्क्वायर एतत् सूत्रम् अस्ति अतः अधुना सूत्रेण समीकरणम् अस्माभिः क्रियते सी आई तु जानन्ति सी आई इत्युक्ते क्लास इंटरवल कति संख्या सन्ति 10 14 अत्र कति संख्या सन्ति इत्युक्ते 5 एव सन्ति सिग्मा एफ डी तत्र 19 कथम् आगतम् अत्र किञ्चित् ज्ञानम् अस्माकं स्यात् वस्तुतः आवृत्तिः यत्र अधिका अस्ति अत्रैव आवृत्तिः अस्ति अवगतं डी निष्कासनं तु जानन्ति यतोहि तत्रैव ततः गणना भवति अतः अत्र 0 उपरि धनात्मक संख्या अधः ऋणात्मक संख्या भवन्ति अतः यदा अस्य अत्र किं भवति इत्युक्ते एफ डी यदा निष्कासनं भवति तर्हि 0 इंटू 6 0 1 इंटू 5 5 2 इंटू 5 10 एवं रूपेण गणना क्रियते अत्रापि तथैव भवति अतः एतेषां योगः यदि क्रियते तर्हि 53 भवति एते ऋणात्मकसंख्यानां योगः यदि क्रियते तर्हि 34 भवति यदा
अत्र -34 एव भवति, प्लस् नास्ति, -34 ऋणात्मक अस्ति खलु। अतः तस्य यदा 53 तः 34 माइनस् क्रियते तर्हि ऊनविंशः आगच्छति। पुनः FD स्क्वायर निष्कासनीयम्। FD स्क्वायर तु जानन्ति एव, FD सामान्य FD आगतं तस्य एव स्क्वायर भवति। अत्र एवं रीत्या निष्कासनं क्रियते चेत् तर्हि सिग्मा FD स्क्वायर भवति 279। अधुना सर्वं मूल्यम् आगतम् अस्ति, अतः सूत्रेण समीकरणं कर्तव्यं। 5 तु ज्ञातं, स्क्वायर रूट 279 डिवाइडेड बाय 40, 40 इत्युक्ते n, 40 इत्युक्ते n, 279 इत्युक्ते सिग्मा FD स्क्वायर, पुनः 19 इत्युक्ते सिग्मा FD डिवाइडेड बाय 40, तस्य एव होल स्क्वायर निष्कासनीयम्। अत्र होल स्क्वायर इत्युक्ते 19 इंटू 19 361, 40 इंटू 40 16। अवगतम्? अत्र कथमिति 361 इत्युक्ते 19 इंटू 19, 40 इंटू 40 16। अनन्तरं पुनः यदा 279 डिवाइडेड बाय 40 क्रियते 6.975 आगच्छति, माइनस अत्र डिवाइड क्रियते एतद् आगच्छति। पुनः एतत् माइनस क्रियते चेत् एषा संख्या आयाति। पुनः अस्यैव रूट ओवर यदा निष्कासनं क्रियते 6.74935 इत्यस्य स्क्वायर रूट यदा निष्कासनं क्रियते तर्हि 2.5979 इति आगच्छति। अतः 5 इंटू 2.5979 कृते एतावत् आगच्छति। अतः HD अन्ततो गत्वा 12.98 आगच्छति। अतः सरलम् अस्ति, केवलं सामान्यतया यदि बुद्धौ गणना क्रियते तर्हि एतद् सरलतया भवितुम् अर्हति। धन्यवादः सर्वेभ्यः।